प्रारम्भं करोतु। अमरकोशः नाम लिङ्गानुशासनं प्रथमं काण्डं रसनाट्यवर्गः निषादर्शभगानार्षमध्यमथैवताः पञ्चमश्चेत्यमी सप्ततन्त्री गण्ठोऽसितासुराः काकलिकले सूक्ष्मे शृणोतु मधुरास्फुटे कलो मन्द्रस्तु गम्भीरे तारोत्तिच्छैस्त्रेस्तिषु नृणामस्तु मध्यस्थोर्वायं समुद्रकण्ठमध्यस्थस्थारक्षितसि गीयते समन्तलयस्त्वेकतालो वीणातुवल्लकी विपञ्ची शातन्त्री सप्तविक्वैवादिनी अतं वीणादिकं वाद्यमानधं मुरजादिकं हंसादिकं सुषितं कांसितालादिकं गणं ततो विटमिदं वाद्यं वादित्रासोद्यनाकम् मङ्गलमुरजाभेदा सङ्ख्यालिङ्ग्योतकास्य स्यादिशपरकोठकाफेरीस्ते दुःखकुमार आनकफलकोसी स्यात्कोणो वीणानिवादनं वीणादन्तप्रकारस्य कुपस्तु प्रतिरगः कोणम्बरस्तु कायोऽस्यावणाहवनिबन्धनम् एकनिमिषं श्रीराम, यू शुड बी लौडर, सम्यक् न श्रूयते. I thought I am telling louder. वाद्यप्रभेदानमरुमड्डुडिण्डिमजच्छराः. Can you hear? Asarya? मर्दलक्षणभोन्येष नर्तकीलासिके समे विलम्बितं मृदं मध्यं तत्त्वमोहनं प्रमात् तालः कालक्रियाणां वयसामिमथा स्त्रियां ताण्डवं नटनं नाट्यं लास्यं नृत्यं च नर्तने तौर्यत्रिकं नृत्यगीतवाद्यं नाट्यमिदं त्रयं भृगुं षष्ठभृगुं स्त्रीवेषधारी पुरुषो नाट्योक्तौ गणिकार्जुका भगिनीपतिरावुत्तो भावो विद्वानथावकः कनको युवराजस्तु कुमारो भर्तृतारकः राजा हट्टारको देवः सत्सुता भर्तृतारिका देवी कृताभिषेकायानितराहुतभट्टिनी अब्रह्मण्याध्योक्तौ राजश्यालसुराश्रियः अम्बा माता तफालास्य बाहुराजस्तुमाशः हत्तिका भगिनी ज्येष्ठा निर्वहणे समे अण्डे अण्डे हलाह्वाने नीचाञ्चेटी सखीं प्रति अङ्गहारोऽङ्गविक्षेपः व्यञ्जकाभिरयो समौ निवृत्ते पुंगसत्त्वाभ्यां द्वेषित्वां युगात्तिके शृङ्गारवीरकरुणात्मकहास्य भयानकाः धीवत्सरौद्रौ सरसा शृङ्गारश्रुतिरुज्ज्वलः उत्साहधनो वीरः कारुण्यं करुणाकृणा कृपादयानुकम्पास्य अनुक्रोशोऽप्यथो हसः हासो हास्यं च बीभत्सं विगतं त्रिश्रितं द्वयम्. Asarya, I cannot see Asarya. What happened? I cannot see Asarya. You need the slides, huh? Asarya. Oh, just a minute. उत्साहवर्धनो वीरः कारुण्यं करुणाकरुणः कृपादयानुकम्पास्यानुक्रोशोऽप्यथो हसः हासो हासं च बीभत्सं विकटं दृष्टितं द्वयम् विस्मयोद्भुतमाश्चर्यं चित्राप्यभैरवं दारुणं भीषणं भीष्मं घोरं भीमं भयानकं भयङ्करं प्रतिभयं रौद्रं तूग्रं वीचिषु चतुर्दशतरस्तासुं प्रीतिभिः सात्वसंभयं विकारो मानसो भावोऽनुभावो पापपोषकः गर्वोऽभिमानोऽहङ्कारो मानश्चित्तसमुन्नतिः दर्पो वलोको रष्टम्भः चित्तोद्रेकस्मयो मदः अनादरः परिभवः परिभावस्तिरस्क्रिया नीडावमानानावज्ञा महेरणमसूक्षणं मन्दाक्षं ह्रीस्रवावीणा पुनः वदतु तत्र. ीढावमाननावज्ञावहेरणमसूक्षणं मन्दाक्षं ह्रीस्रपाव्रीडा लज्जासापत्रपान्यतः शान्तिस्थितिक्षाभिध्यातु फलस्य विषये स्पृहा अक्षान्तरीक्ष्या सूयातु दोषारोपो गुणेष्वपि वैरं विरोधो विद्वेषः मन्यशोकौ तु स्त्रियां पश्चात्तापोऽनुतापश्च विप्रतीचार इत्यपि कोपक्रोशामशरोचप्रतिकारकृतिस्त्रियाम्. Jaya? Just a minute. I'll change the slide.
शुचौ तु चरिते शीलम् उन्मादश्चित्तविभ्रमः प्रेमानाप्रियता हार्दम् प्रेम स्नेहोऽथ दोहदम् इच्छाकाङ्क्षा स्पृहेहा किमाचार्य वदतु वदतु वाञ्छालिप्सा मनोरथः कामोऽभिलाषस्तर्षश्च सोऽत्यर्थं लालसाद्वयोः उपाधिर्ना धर्मचिन्ता पुंस्याधिर्मानसी व्यथा स्याच्चिन्ता स्मृतिराध्यानम् उत्कण्ठोत्कलिके स्वने उत्साहोऽध्यवसाय स्यात् सवीर्यमतिशक्तिभाक् कपटोऽस्त्रीव्याजदम्भः उपोधय अपधय छद्मकैतवे अपधयश्चद्मकैतवे कुसृतिर्निकृतिशाठ्यं प्रमादो नवधानता कौतूहलं कौतुकं च कुतूहलम् स्त्रीणां विलास बिभ्भोक विभ्रमालितं तथा हेलालीलेत्यमीहावाः क्रियाशृङ्गारभावजाः द्रवकेलिपरीहासाः क्रीडालीलासनर्म च व्याजोपदेशो लक्ष्यं च क्रीडाखेला च कूर्दनं घर्मो निदाघस्वेदः स्यात् प्रलयो नष्टचेष्टता अवहिताकारगुप्तिः समौ संवेगसम्भ्रमौ स्यादाच्छुरितकं हासः सोत्प्रासस्य मनाक्स्मितम् मध्यमस्याद्वहसितं रोमाञ्चो रोमहर्षणं कन्दितं रुदितं पृष्ठं जृम्भस्तु त्रिषु जृम्भणम् विप्रलम्भो विसंवादः रिङ्गणं स्खलनं समे स्यान्निद्राशयनं स्वापः स्वप्नः संवेश इत्यपि तन्द्री प्रमीला भ्रुकुटिस्त्रियाम् अद्यष्टिः स्यादसौम्येष्णि संसिद्धि अदृष्टिः स्यात् अदृष्टिः अदृष्टिः सरि अदृष्टिः स्यादसौम्येष्णि संसिद्धि प्रकृतित्वमे स्वरूपं च स्वभावश्च निसर्गश्चाथवे पथुः कम्पोऽथ क्षण उद्धर्षः मह उद्भव उत्सवः इति अमरसिंहप्रणीते नामलिङ्गानुशासने प्रथमकाण्डे नाट्यवर्गः अस्तु तथा अस्ति वा नास्ति समापयतु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः अस्तु श्वः मेलिष्यामः